ेन प्रकटेन वा चन्द्रोदानन्दम् सदाशोमहं बले शञ्झमे वयश्च मे व्रियञ्छेरुगामश्च मे गामश्च मे सोमरसश्च मे देवो देवाना ष्टवस्तमेव सश्च मे वश्च मे द्रविणञ्च मेयन्ता च मे दत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च ॐ शान्तिश्च मधुक्षरन्दिन्दवाः मा द्वीये मधुनक्तमदोषतो मधमत्पार्थिवं रजा मधोद्योरस्तु नः पिता मधुमान्नो वनस्वतेर्मधुमास्तु सूर्यायुकमिवन्दना मृत्योर्मोक्षीय मामृदामहे सुगन्धिम्बस्तिवर्धनं मामृदाद त्रि अम्बकं व्यजामयेषु हन्निम्बस्ति